त्रितलं त्रिकुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्म पाप संहारं एक बिल्वं शिवार्पणम् त्रिशाखैः बिल्वपत्रैश्च हैतित्रैः कोमलैः शुभैः शिवपूजां करिष्यामि एक बिल्वं शिवार्पणम् अखंड बिल्वपत्रेण पूजिते नंदिकेश्वरे शुद्ध्यायन्ति सर्व पापेभ्यो एक बिल्वं शिवार्पणम् शालिग्राम शिलामेका विप्राणां जातु जार्पयेत् सोमयज्ञ महापुण्यम् एक बिल्वं शिवार्पणम् दंडिकोटि सहस्राणि वाजपेय शतानि च कोटि कन्या महादानम् एक बिल्वं शिवार्पणम् लक्ष्म्यास्तननुत उत्पन्नम् महादेवस्य च प्रियम् बिल्ववृक्षं प्रयच्छामि एक बिल्वं शिवार्पणम् दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनं अघोर पाप संहारं एक बिल्वं शिवार्पणम् काशीक्षेत्र निवासं च काल भैरव दर्शन प्रयाग माधवं दास्त्वा एक बिल्वं शिवार्पणम् मूलतो ब्रह्म रूपाय मध्यतो विष्णु रूपेने अग्र्यतः शिव रूपाय एक बिल्वं शिवापनम् बिल्वाष्टकमिदं पुण्यम् यः पटे शिव सन्निधा सर्वपाप विनिमुक्तः शिवलोकं वाप्नुयातः इति बिल्वाष्टकं संपूर्णम्।